हरि ओम। अहम इदानीमस्मि बाकुरा मंडलस्य तत्र जयपुर इति यत् अरण्यमस्ति तन्मध्ये वाकादः इति ग्रामः अस्ति। तस्मिन् ग्रामे अद्य कर्मयोगी इति अखिल भारतीय सेवा संगठनं तस्य वार्षिक सभा प्रचलति। इदानीं बालकाः प्रदर्शयन्ति योगासनम्। इदानीम् आसन प्रदर्शनं प्रचलति। आसनं प्रदर्शयति अत्र स्थानीयाः आदिवासी जनजाति संप्रदायानां शिशवः। अर्धकोटिचक्रासनम् इदानीं विवक्षया तत्र आसनं प्रदर्शयन्ति बालकाः बालिकाः। अत्र आसनं प्रचलति। कर्मयोगी सेवा संगठनस्य वार्षिक सभा अत्र प्रचलति। अत्र बहु दूरतः भारतवर्षस्य विविध प्रान्ततः जनाः अत्र समागता। इदानीम् आसनप्रदर्शनं भारतीयसंस्कृतेः तत्र अन्यतम अङ्गस्वरूपः। आसनं पतञ्जलेः यत् अष्टाङ्गयोगाः सन्ति तन्मध्ये यम नियम आसन प्राणायाम ध्यान धारणा प्रत्याहार ध्यान धारणा समाधि अत्र आसनं प्रचलति। अत्युत्तमतया अत्र आसन प्रदर्शनं प्रचलति। अत्र मातृमण्डली अन्ये सर्वे अत्र समागताः। अतीव सुन्दरतया अत्र आसन प्रदर्शनं प्रचलति। अत्र जयपुर अरण्यमध्ये एकस्मिन् बृहत् प्राङ्गणे अत्र आसन प्रदर्शनं तथा योगादिकं तस्य प्रदर्शनं प्रचलति। अत्युत्तमतया अत्र आसनं प्रदर्शयन्ति शिशवः। अस्माभिः दृश्यते तेषां प्रदर्शनी शैली। एकवारं वयं द्रष्टुं शक्नुमः कीदृश सुन्दरतया अत्र प्रदर्शनं प्रचलति। अहो मनोहरम्। अंकतलद्वारा अत्र 1 2 3 एवं अंकतलद्वारा 10 दशः अत्र प्रदर्शनं प्रचलति।